चिन्तामण्यः सर्वे सर्वलोकः चेरता सुरम्भैन्ये वृक्षारेण्ये गोष्ठीं चक्रुर्मनोरमां रक्तान्तेन महातेजा व्यासशिख्यो महायशा सुतं तमायातो हरिस्वरं तमायान्तं समालोक्य सुतं साक्षात् पार्वमहने सर्वे समुत्थाय सोऽन्ताध्यात् बोधनान् सोक्तां सहसा भक्तां मुनि परं वैष्णवां नमामि दण्डवत् भूमौ सर्वधर्महृदाम्बरः बलाश्रेर्महाबुद्धिः धत्ते समुनिशतमहोपास सत्सो मध्ये सर्वे मुनिशतमः बधनाञ्जलिनोवाच निर्वाचमियान्तः सोऽन्कोवाच महर्षेषु सर्वगः कलिकाले समागते तेनोपायन भगवान् हरिभक्ति भवनाम कलो सर्वे भविष्यन्ति पाप कर्म परायणा वेद विद्या विहीना सते खां श्रेयं कथं होयत् कलो वर्णः कथं प्राणा लोका स्वल्पाय तथा निर्धनाश्च भविष्यन्ति नाना पीडा प्रपीडिता प्रयास साध्यं त्व तस्मात् करिष्यन्ति कालो न सुकृते जरा सुकृते खोपनिष्ठे प्रवृत्ते पाप कर्म सबल से सर्वे गमिष्यन्ति दुराशा स्वल्प सर्वे जल सत्वहता भवेत् महापुण्यं तथा कथय सुप्रय सोपदेशि पुण्यं पापं वा कुर्ते जनो भवेत् शास्त्रे कुनिश्चितं वा पुण्योपदेशि सत्याके शिवस्य पापायां विरोचत्वार्थे सोपमान ज्ञानं सम्प्राप्त संसाराय प्रारम्भ्य कामरत्निरत्नि सपर कन्नड़ा स्वर्गीयं सुतेनुनं नरुद्धरो हर्य व्रतेन तपसा किंवा प्राप्ते बाद तत्फलं तत्सर्वं श्रोतुमिच्छामि कथस्व महामते त्वमेव मुनिशास्त्रः वेदवेदाङ्ग पारगः तज्जने वक्तव्यः सन्दासासितः सुतोवाच धन्योऽसि मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणी यतः समस्तभूतानां हितः वंशात् सर्वदा सुन्थोनं प्रवक्ष्यामि त्वा श्रोतुमुक्ते नार्दिमुक्तः स भगवान् कमलापतिः सुरवर्षे तथा प्राह तच्छुद्धं समाहिता एकदानार्दो दोगी नानानुग्रहकाङ्क्ष्यान् पञ्चतां वृद्धां लोकामृतलोकोपागताः तच्चित्वा जना सर्वे नानादुःखसमन्विता नानायोनिसुत्पन्ना क्लेशन्ते पापकर्मभिः तेनोपायं तेषां दुःखनाशो भवे ध्रुवम् इति संचिन्त मनसा विष्णुलोकङ्गतस्था तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला बहु दृष्ट्वा तं देवदेवेशं अस्तुतं मुक्तकर्मे नमस्ते वाङ्मनोचितरूपाय शक्ते आद्मध्याहीनाय निर्गुणाय गुणात्मने सर्वे कामाद्भूताय भक्तानामार्तिनाशने सुप्राप्तं नाथप्रभाक्तं श्रीभगवानुवाच किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कक्षा स महाभाग तत्सर्वकक्षां ते नादोवाच मृतलोक जनाः सर्वे नानादुःखसमन्विता नानायोनिसुत्पन्ना लघुपायं तद्वत् सर्वं श्रोतुमिच्छामि कृपा ते मे श्रीभगवानुवाच साधुपुरुषं त्वावस्था लोकानुग्रह कामया व्रतवासी महापुण्यं स्वर्गे होवे तदुर्लभं तव स्नेहमया प्रकाशित गुणा सत्यनारायण देवं समर्विधान्तः कृत्वा साध्यं सुखं मुक्ता पर तत्र मोक्षमान् लभेत तच्छ्रुत्वा भगवता नादं पुनर्वं कृतनादोवाच किं फलं किं विधानं च कृतं केन व्रतोत्तमं विष्टानुगृहीतदाहि तद्व्रतं श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्य प्रवर्धनं सौभाग्यसन्तत्करं सर्वत्र यस्मिन् कस्मिन् दिने मर्त्यभक्तस्य धातुवन्तः सत्यनारायणो जगोदते सेवितां के ब्राह्मणे वन्दे शैव शैतो धर्मतत्परः नैवेद्यो भक्तात्मकं ब्रह्मा फलं घृतं क्षीरं गोधूमः चतुर्णकम् अभावे सारिचूर्णं वा शर्करा च गुणं तथा सपादं सर्वक्षामि एके कृत्वा निवेदयेत् विप्राय दक्षिणां दद्यात् कथं कृत्वा सब करेत् ततः स्वगृहं गच्छ सत्यनारायण स्मरन् वंकृत्य मनुष्याणामन्ता सिद्धं भवेत् ध्रुवं विशेष सकलयुगे नान्योपायं तस्मिन् भूतले कथं किम प्रविशाम कृतं केन अपराधः कश्चित् काचित् परिवासी विप्रासी च निर्धना सुधा कृष्णाकुलो भुक्ता सत्य भवन्ते महन् दुःखं ब्राह्मणं युक्ता भगवान् ब्राह्मणभ्यः वृद्धः ब्राह्मणोपक्षणस्य प्रमच्छति किमर्थ भवन्ते विक्रमः विक्रमः ब्राह्मणोऽसि दलितोऽहं भवन्ते महन् उपायं जानात् कृपया कक्ष प्रभो ब्राह्मणोवाच सत्यनारायणो विष्णुवान् फलप्रदं साधुं तस्मिन् दिने विप्र प्रचुरं धर्मात्मान् तेन बन्धुः साधसत्मा तेन सद्दुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बहुवता प्रभावसतप्रभृतं कालं वासि वासि कृतं सुतोवाच एवं नारायणं देवं व्रतं ज्ञात्वा ज्योतं सर्पावविनिर्मुक्तं दुर्लभं मोक्षमवात्मा सुधांसं चक्षुस्तदेव सद्दुःखं नारायणेन सदैव नारायणो कर्णादाय महात्मने ममापि प्रयत्मन्या कक्ष्यामि ते त्वं भोवाच तस्मात् प्रवृत्तं पक्षमाङ्गत्यमने तत्सर्वं श्रोतुमिच्छामि तथा अस्माकं तथा सुतोवाच शृणुध्वं यत् सर्वे तस्वादेन बन्धुवेदाजुर्वृथाभिभवेश्वरया बन्धुवेश्वरेण सार्धव्रतं कर्तुं समर्थाय तस्मिन् तत्र कालिकेषु समागतः बहिर्गास्तं संस्थाप्य विप्राङ्गन्दनमिव कृष्णाय पीडितात्मा किं च किं फलमाप्तुवाच सत्यनारायणं सर्वत्र विजयप्रदं धनधान्य सर्वकायत्वं तस्य प्रसादं धनात् क्रमः तदस्तु तद्व्रतं ज्ञात्वा काष्ठकातः पापोजलं प्रसादं च भुक्त्वा तं नगरमिव सत्यनारायणं देवं चिन्तितमानसः काष्ठं नगरे कुरुमहमिति सञ्चिन्तमनसा काष्ठं कृतात्मस्तया दगामि नगरे रम्ये धनिनां तद्दिने काष्ठमूल्यं तद्युग्नां प्राप्तवान् सौ तथा प्रसन्न हृदयं सुपक्वं कदलीफलं। शर्करा घृतुग्धं च गोधूमसत्वनकं प्रत्येकं सपादं च घृत्वा स्वगृहं ततो बन्धुं समाहूय चकार तद्व्रतस्य प्रभावेन धन पुत्रान्तो भवेत् इह लोके सुखं भूत्वा पश्चात् सत्यं परं पुनः प्रवक्ष्यामि सुषुमसुत महासुदुर्गामुखो नाम नृपतिर्वर्यां वहति सत्यवादियो जवालयं प्रतिदिने दिने धनं दत्त्वा स्वीयान् सन्तोष्य सुधिधार्या तत्त्वं दाता सरोजनास्ति भद्रशीला सिन्धुतिरे करोर्मुने एतस्मिन् तत्र साधुलेखा समागता वाणिजाथ भोधने रत्ने परिपूरितां नावसंका तत्तीर प्रवचमिनान्त साधुवाच किं जयपुरुषे राजन् भक्तुच्यन्ते सा प्रकाशं पुरुषं राजोवाच पूजनं कृते साधु विष्णुस्तोते सा सुन्दारि पुत्रादि प्राप्त मया प्रतिवाच ततो ऋत्वा राजाराम धर्मतः सागरं कथे मे राजव्रत में तत्करो ममापि संतृप्तिर्नास्ति तद्वृतं ततो विधान्तो राज्यमुखाद्व्रतं कृत्वा परंहार्थमाप्तमान् ततो निर्वर्तसानन्दो गृहमागतः भार्या कथं व्रतं तत्सन्तति कथ्यते तस्य भार्या लीलावती सती गर्भयुक्तानन्दिता परायणा पूर्णे गर्भे ततो जाता बालिका सा निर्बला दिने दिने वर्धमाना शुक्लपक्षे सा सती ततो बलिक्षुताया स जातकर्मादिकं च नाम्नां कलावती चेति तन्नामकरणं कृतो लीलावती प्राह स्वामी रङ्गभद्रमतः न करोति मठमगासुरकरिसाङ्गतं तेति भार्या समस्या स जगाम नगरं प्रति तथा कलावती कान्या पठित्वा प्रतिवेशनवरंशे तस्मादकम्पनि पुत्रं समादाय रोहितदुष्टा तद्वान् सा कन्या विधान ततो भागवशातेन विस्मितं कर्तुं त्वं कालविशासा वाणिजातरत्नसामात्रा सहितो बलिका रत्नसारपुरे रम्य गत्वा समीपतः वाणिज्यं कुरुते साधुता मात्रा श्रीमता सह पूर्णैर्भार्या नगरे चन्द्रकेतुनिपस्थितम् एतस्मिन् काले सत्यनारायण बृहस्पत्यामालोकं दुःखं भविष्यति तस्मिन् धन्वाराय तस्य लोके तेन दूतान् समाहूय ततो समायाता प्रातजनोपरि च दृष्ट्वा कारागारे विचारे माया सञ्जवसनो तस्पश्चात्योर्जहे माया चतुष्टाधनमादिव्यासमायुक्ता आदिव्यासमायुक्ता पीड़ा प्रपीड़ितान् चिन्ता प्रामुक्ता भ्रम च गृहे गृहे तथा किलाप्तिकान भ्रम च पद्मासने कस्मिन् सुधाता मन्दिरं गत्वा पुनः तदा माता वर्तन कर्तुं संहृता तौसुता सा परिभार्या सत्यनारायण समर्थं कुर्ते साधु बन्धे सुनेता भाति सत्यं पुनः पुनः प्रार्थना सन्त मदति तेन तेन तुष्टेषु सत्यनारायण प्रभु दर्श्यामा स्वप्ने चन्द्रकेतुं बन्धनं मानिजन्मोचितां शिक्षा विराजन धनपति राजानां ध्यान गमक भवत् तत्त्वात् सुनीता उद्देश प्राह पूर्णनापति बद्धो महाजनो शीघ्रं मुचितो परिचितो आन्तो परिचितो मुदितो नगरवसनाथ स्मरन्तो प्रवृत्तां भव्यबलौआ राजा भैच प्रोवाच सादरमतः देवात् प्राप्त दुःखदानिनास्त्यहं छोर्कर्मार्कं शुक्लां बद्धो शीघ्र स्वभावते समागतो श्रीमान यात्रां कृत्वा तथा मंगलाचार कृत्वा ब्राह्मणाय धनुं पार्कं नगरं यकीयदङ्गुले गते साधु सत्यनारायण प्रभु जिज्ञासां कृत्वा साधु ततो तवा ततो महाजनो कक्षां प्रथां होतनि मुद्रालोधिमि शशिलता पत्राध्यं तेव वर्ततो तनु भवानि छुडग्धवतं श्रुता सत्यं भवतद्वचः हे मुक्ताकृत सिद्ध दण्डित संयुक्तं गते दण्डिते स्थापस्य विस्मितं परममेव लता पत्रादिकं दृष्ट्वा मुच्यतो तमुद्भोल लघु संज्ञावृतो भुजितो भवतु जामाता दुष्टः कान्तो वचनोद्मबृहत्मर्थं पुरुषत्वं सापेक्षस्य दण्डिनाशक्ते चेत् सर्वं हि कर्तुं हर्तुं न संशयः अतः त्वां शरणं जीवंसितार्थो सचि तस्य वा कासङ्गता दृष्ट्वा तु प्रवासाद्रमया दुरात्मना मुह्यत माया समाचाराय पुनः पुनः मम आज्ञा दुर्लब्धे लब्धं मुखं मोहर्मो तस्य न दानन्ति गुरं पन्तवाचरितं भो मूढहं प्रोक्तं जानं गोष्ठास्तं माया प्रसीदं पूजिष्यामि सर्ववित्रं मित्रं संवित्तं पाहि मां शरणं गतं श्रुत्वा स्वात्कं वाक्यं प्रत्युच्चोदनार्थमान्तर्यता ततो नाम मारुरदृष्ट्वा पूजां प्रज्ञा सदैव सत्फलं पक्षितत्वं तत्त्वा सुनिसाद पूजा सुखाय भावजी मा कर्म साधु तथा नावं संवाहवेगेन स्वदेशे मा तस्मात् दामात्रं ग्रह पश्चात् सुगुणिमो दूतं च प्रेषामास विश्वसरसकं ततो सोनगरं गत्वा साधुर्भार्या ब्लोक प्रवाह आगतो बन्धुवेगे बहुधान्ता सुप्रमाः शीघ्रमागच्छ साधु दर्शनाय इति मातृव्रतं श्रुत्वा व्रतं कृत्वा समाप्य प्रसादं च परित्यज्य गता सा पति प्रति तेन जले निजमन्ते तथा कलाप्तिकानां न विलोकरिदं पति शोकेन महता तत्र। न जाने केन अतिशोके पूजां करिष्यामि भवित्रिया इति सर्वार्थमाहुया कक्षसमरोर्थं नत्वा जगाद्वसनैवेद्यमान्तागतं त्वां दृष्ट्वा भवतत्पतिया गृहं गत्वा प्रसाद भुक्त्वा चाप्ति चेत् पुनः लब्धभक्तिः साधो भविष्यति न संशयः तथा अपस्तप्रणागतपतिनाब्दने सहितां गृहं वो याम्बं विलम्बं कुरुखे कथं तच्छ्रुत्वा कनिकावकं पूजां संक्रान्तं पूजां कार्दो त्रिलोकतुं पश्चात्।